श्री पुरुष सूक्तम् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृष्ट्वा अत्यधिष्ठन्तसाङ्कुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानघ यतन्नेनातिरोहति एतावानस्य महिमा अधोऽध्यायाहुं च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽत्व उदयत्पुरुषः पादोऽस्य गेहवत्पुनः तदो विस्पन्द्यक्रामत् शासनानसनेहभि तस्मात् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमदो पुरः यत्पुरुषेण अविशा देवायज्ञमतन्वतः वसन्तो अस्यासि ताज्यं क्रीस्वयुष्मत्सरत्तविः सप्तास्यातन्वहृदयः त्रिसप्तसमितः कृताः देवायत्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं पर्गिषि प्रौसन् पुरुषं जातमक्रतः तेन देवा अयजन्त सात्यारुषयश्च ये तस्मात् यज्ञात् सर्वहुतः संवृतं पृषदाज्ञं पशुहुं चक्रे वायव्यान् आरण्यान् ग्राम्याच्चये तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जिञ्जिरे चन्दाहुंसि जिञ्जिरे तस्मात् यजुस्तस्मात् जायत तस्मादश्वा अजायन्त एके शोभायादतः गावोह जिञ्जिरे तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कदिता व्यकल्पयन् मुखं किमस्य कौ बाहु खावूरुपादा उच्यते ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः पत्न्याकुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखातिन्द्रस्ताग्निश्च प्राणात् वायुरजायत नाप्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिस्थिसहस्रोऽस्त्रात् तदा लोकाहुमकल्पयन् वेदागमेदं पुरुषं मगान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वापि वदन् यदास्ते ताता पुरस्तात्यजात खार चक्रप्रविद्वान् प्रतिसहस्रः तमेवं विद्वानमृत इह भवति नान्यपन्था अयनाद विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते गणागं महिमान ससन्ते यत्र पूर्वे सात्या सन्ति देवाः अप्यसम्भूतपृथिव्यैरसाः च विश्वकर्मणः समवर्तदादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वामाजनमग्रे वेदागमेदं पुरुषं मगान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यपन्था विद्यते यनाय